ीपादश्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवादिदेव भावग्राह्य क्लेशहारिं सुकीर्ते घोरात्कष्टादुत्तरास्मान्नमस्ते त्वं नो माता त्वं पिताब्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वम् त्वं सर्वस्वन्नो प्रभो विश्वमूर्ते घोराकष्टा तुद्धरास्मा नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदन्यं पुत्रातारं नो वीशईशास्त्रच्यूते ष्टादुद्धरास्मा नमस्ते नान्यस्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात्कष्टादुद्धरास्मा नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिम् सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरा कष्टा दुद्धरास्मा नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठेऽन्यतो भक्त्या स श्रीदत्तप्रियो भवेत् पादश्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवादिदेव भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात्कष्टादुदरास्मान्नमस्ते त्वं नो माता त्वं पिताब्तोधिपस्त्वं त्राता योगक्षेमकृत्सगुरुस्त्वम् त्वं सर्वस्वन्नो प्रभो विश्वमूर्ते घोरात् नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदन्यं त्रातारं नो वीष ईशास्य जूते घोरात्कष्टात् ना ्यस्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता पूर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मा नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिम् सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरा कष्टा दुद्धरास्मा नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेऽन्यतो भक्त्या स श्रीदत्तप्रियो भवेत् ी पादश्रीवल्लभत्वं सदैव श्रीदत्तास्मान् देवादिदेव भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात्कष्टादुत्तरास्मान्नमस्ते त्वं नो माता त्वं पिताब्तोऽधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वम् त्वं सर्वस्वन्नो प्रभो विश्वमूर्ते कष्टा कष्टादुद्धरास्मा नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदन्यं त्रातारं नो वीष ईशास्य जूते ष्टादुद्धरास्मा नमस्ते नान्यस्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता पूर्वात्रेयानुग्रहं पूर्णराते होरात्कष्टा दुर्धरास्मा नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिम् सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरा कष्टा दुद्धरास्मा नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनम् प्रपठेऽन्यतो भक्त्या स श्री दत्तप्रियो भवेत् ी पादश्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवादिदेव भावग्राह्य क्लेशहारिन् सुकीर्ते घोरात्कष्टादुद्धरास्मा नमस्ते त्वं नो माता त्वं पिताब्तोऽधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वम् त्वं सर्वस्वन्नो प्रभो विश्वमूर्ते घोराकष्टा दुद्धरास्मा नमस्ते पापं तापं व्याधिमाधिं च दैन्यम् भीतिं क्लेशं त्वं हराशुत्वदन्यं त्रातारं नो वीशईशास्य जूते घोरात्कष्टादुद्धरा नमस्ते नान्यस्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मा नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिम् सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोराकष्टा दुद्धरास्मा नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेऽन्यतो भक्त्या स श्रीदत्तप्रियो भवेत् इति श्री वासुदेवानन्द सरस्वती विरचितम् श्री दत्तात्रेय प्रार्थनास्तोत्रम्पूर्णम् गतिने स विरागजाला मनोदरीता जडभासगेला साक्षात् परात्मा मज भेदवेला